अथ 46 सर्गः। तया परुषमुक्तस्तु कुपितो राघवानुजः सविकाङ्क्षन् वृषम् रामम् प्रतस्थेन चिरादिव। तदा साद्य दशग्रीवः क्षिप्रमन्तरमास्थितः अभिचक्राम वैदेहीम् परिव्राजकरूपधृक् श्लक्ष्णकाशाय संवीतः शिखी छत्री उपानही वामे चांसेव सज्याथ शुभे यष्टिकमण्डलू परिव्राजकरूपेण वैदेहीमन्ववर्तत। तामाससादातिबलो भ्रातृभ्याम् रहिताम् वने रहिताम् सूर्यचन्द्राभ्याम् सन्ध्यामिव महत्तमः तामपश्यत्ततो बालाम् राजपुत्रीम् यशस्विनीम् रोहिणीम् शशिनाहीनाम् ग्रहवद्भृशदारुणः तमुग्रम् पापकर्माणम् जनस्थानगताद्रुमाः सन्दृश्य न प्रकम्पन्ते न प्रभाति च मारुतः। शीघ्रस्रोताश्च तम् दृष्ट्वा वीक्षन्तम् रक्तलोचनम् स्तिमितम् गन्तुमारेभे भयाद् गोदावरी नदी रामस्य त्वन्तरम् प्रेप्सुर्दशग्रीवस्तदन्तरे उपतस्थे च वैदेहीम् भिक्षुरूपेण रावणः अभव्यो भव्यरूपेण भर्तारमनुशोचति अभ्यवर्तत वैदेहीम् चित्रामिव शनैश्चरः सहसा भव्यरूपेण तृणैः कूप इवावृतः अतिष्ठत्प्रेक्ष्य वैदेहीम् रामपत्नीम् यशस्विनीम् तिष्ठन् सम्प्रेक्ष्य च तदा पत्नीम् रामस्य रावणः शुभाम् रुचिरदन्तोष्ठीम् पूर्णचन्द्रनिभाननाम् आसीनाम् पर्णशालायाम् बाष्पशोकाभिपीडिताम् सताम् पद्मपलाशाक्षीम् पीतकौशेयवासिनीम् अभ्यगच्छत वैदेहीम् हृष्टचेता निशाचरः दृष्ट्वा कामशराविद्धो ब्रह्मघोषमुदीरयन् अब्रवीत् प्रश्रितम् वाक्यम् रहिते राक्षसाधिपः तामुत्तमाम् त्रिलोकानाम् पद्महीनामिव श्रियम् विभ्राजमानाम् वपुषा रावणः प्रशशंसः रौप्यकाञ्चनवर्णाभे पीतकौशेयवासिनी कमलानाम् शुभाम् मालाम् पद्मिनीव च बिभ्रति ह्रीः श्रीः कीर्तिः शुभा लक्ष्मीरप्सरा वा शुभानने भूतिर्वा त्वम् वरारोहे रतिर्वा स्वैरचारिणी समाः शिखरिणः स्निग्धाः पाण्डुरादशनास्तव विशाले विमले नेत्रे रक्तान्ते कृष्णतारके विशालम् जघनम् पीनमूरू करिकरोपमौ एतावुपचितौ वृत्तौ संहतौ सम्प्रगल्भितौ पीनोन्नतमुखौ कान्तौ स्निग्धतालफलोपमौ मणिप्रवेकाभरणौ रुचिरौ ते पयोधरौ चारुस्मिते चारुदति चारुनेत्रे विलासिनी मनोहरसि मे रामे नदीकूलमिवाम्भसा करान्तमितमध्यासि सुकेशे संहतस्तनी नैव देवी न गन्धर्वी न यक्षी न च किन्नरी नैवम् रूपा मया नारी दृष्टपूर्वा महीतले रूपमग्र्यम् च लोकेषु सौकुमार्यम् वयश्च ते इह वासश्च कान्तारे चित्तमुन्माथयन्ति मे सा प्रतिक्राम भद्रम् तेन त्वम् वस्तुमिहार्हसि राक्षसानामयम् वासो घोराणाम् कामरूपिणाम् प्रासादाग्राणि रम्याणि नगरोपवनानि च सम्पन्नानि सुगन्धीनि युक्तान्याचरितुम् त्वया वरम् माल्यम् वरम् गन्धम् वरम् वस्त्रम् च शोभने भर्तारम् च वरम् मन्ये त्वद्युक्तमसि ते क्षणे का त्वम् भवसि रुद्राणाम् मरुताम् वा शुचिस्मिते वसूनाम् वा वरारोहे देवता प्रतिभासि मे नेह गच्छन्ति गन्धर्वा न देवा न च किन्नराः राक्षसानामयम् वासः कथम् तु त्वमिहागता इह शाखामृगाः सिंहाद्वीपि व्याघ्रमृगावृकाः वृक्षास्तरक्षवः कङ्काः कथम् तेभ्यो न बिभ्यसे मदान्वितानाम् घोराणाम् कुञ्जराणाम् तरस्विनाम् कथमेकामहारण्ये न बिभेषि वरानने
कासिकस्य कुतश्च त्वम् किन्निमित्तम् च दण्डकान् एकाचरसि कल्याणि घोरान् राक्षससेवितान् इति प्रशस्ता वैदेही रावणेन महात्मना द्विजातिवेषेण हितम् दृष्ट्वा रावणमागतम् सर्वैरतिथिसत्कारैः पूजयामास मैथिली उपानीयासनम् पूर्वम् पाद्येनाभिनिमन्त्र्य च अब्रवीत् सिद्धमित्येव तदा तम् सौम्यदर्शनम् द्विजातिवेषेण समीक्ष्य मैथिली समागतम् पात्रकुसुम्भधारिणम् अशक्यमुद्वेष्टुमुपायदर्शनान्यमन्त्रयद्ब्राह्मणवत्तथागतम् इयम् वृषी ब्राह्मणकाममास्यतामिदम् च पाद्यम् प्रतिगह्यतामिति इदम् च सिद्धम् वनजातमुत्तमम् त्वदर्थमव्यग्रमिहोपभुज्यता निमन्त्र्यमाणः प्रतिपूर्णभाषिणीम् नरेन्द्रपत्नीम् प्रसमीक्ष्य मैथिलीम् प्रसह्य तस्याहरणे दृढम् मनः समर्पयामास वधाय रावणः ततः सुवेशम् मृगयागतम् पतिम् प्रतीक्षमाणा सह लक्ष्मणम् तदा निरीक्षमाणा हरितम् ददर्श तन्महद्वनम् नैव तु रामलक्ष्मणौ इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 46 सर्गः।